श्रीगुरुभ्यो नमः। यदि केवलं वाक्यबलेनैव आत्मानं प्रतिष्ठापयामः तदा किं भवति? परोक्ष एव भवति आत्मा अल्लवे। किन्तु अत्र अनुभवानां विचारः, अनुभवानां परीक्षा कस्य क्रियते, कस्य कर्तुं शक्यते? अनुभवे विद्यमानस्य वा अविद्यमानस्य वा? परीक्षा कस्य शक्यते कर्तुं? केवलं अन्यस्य अभिप्रायाणां परीक्षा शक्यते कर्तुं? परीक्षा इत्युक्ते वेरिफिकेशन् इत्यर्थः। वेरिफिकेशन् इत्युक्ते अनुभवानुसारित्व अननुसारित्व विवेकः। तेन उक्तं, शास्त्रवाक्येन उक्तं, यदि अनुभवानुसारी न वा, अनुभवानुसारी अस्ति न वा इति वेदनाय अनुभवः एव परीक्षितव्यो भवति। अन्योपि विषयः, अत्र ब्रह्म सर्वथा न अप्रसिद्धः। ब्रह्म न अप्रसिद्धः। यत्तत्त्वं वेदितुमिच्छामः तत्तत्त्वं न अप्रसिद्धः। तत्त्वं तु प्रसिद्ध एव। तत्त्वं तु सर्वथा प्रसिद्धः, पूर्णतया प्रसिद्धः। प्रसिद्ध इत्युक्ते सर्वेषाम् अनुभवसिद्धः इत्यर्थः। प्रसिद्ध इत्युक्ते अनुभवसिद्धः। तर्हि अत्र अविद्या उच्यते। कुत्र अस्ति, कीदृशमस्ति? अविद्या यदि ब्रह्म सर्वेषाम् अनुभवसिद्धश्चेत्, सर्वलोकानुभवसिद्धश्चेत् ब्रह्मतत्त्वं, तर्हि अविद्या इति उच्यते। कुत्र अस्ति, कथमस्ति? कुत्र अस्ति, कथमस्ति? यदि ब्रह्मतत्त्वं पूर्णतया आच्छादयति, ब्रह्मतत्त्वं पूर्णतया आच्छादयति, ब्रह्म सर्वथा अज्ञातमेव, अन्वेष्टुं न शक्यते। कथम् अन्वेष्टुं शक्यते? सर्वथा अज्ञातः अन्वेष्टुं शक्यते किं? न शक्यते। सर्वथा अज्ञातः अन्वेष्टुं न शक्यते। कथं न शक्यते एव? न जानीमः तदस्ति वा न वा, कथमस्ति, केन रूपेण अस्ति, कुत्र अस्ति, न किमपि जानीमः। तत्र अन्वेषणं कथं शक्यते कर्तुम्? अत एव अनुभवे विद्यमानः, अनुभवसिद्धः, सर्वानुभवसिद्धः, सर्वलोकानुभवसिद्धः एव ब्रह्म। सर्वलोकानुभवसिद्धमेव ब्रह्म। तद्ब्रह्म केन प्रतिबद्धः? अविद्यया प्रतिबद्धः। कीदृशोऽयम् अविद्या? कीदृशीयम् अविद्या इत्युक्ते तस्यैव अन्यथाग्रहणरूपेण अविद्यया प्रतिबद्धः। अन्यथाग्रहणरूपया अविद्यया, अन्यथाग्रहणरूपमेव। तदेव किञ्चित् अन्यथा मन्यते। यत्र अन्यथाग्रहणमस्ति तत्र वस्तुनः सर्वथा अभावो नास्ति, सर्वथा अज्ञातत्वं नास्ति। यत्र अन्यथा ग्रहणमस्ति तत्र स्वरूपस्य सर्वथा अग्रहणं न भवति। एवं किल? अयं विषयः। द्वितीयस्तु, कस्यचिदपि आश्रयणेनैव अयम् अनुभवः, अयम् अधुना विद्यमानभ्रान्त्यनुभवः, इदं भ्रान्ति वा सत्यं वा इति कथं शक्यते निश्चेतुम्? अयम् अनुभवः भ्रान्तिरूपो वा सत्यरूपो वा कथं शक्यते? यदि सत्यरूप अनुभवः, वास्तविकानुभवः अनुभवे अस्ति चेत् तत्तुलनया इयं भ्रान्तिः इति निश्चेतुं शक्यते। तत्तुलनया तुलनार्थं वास्तविक अनुभवः भवेत्। तत्र वास्तविक अनुभवः अस्ति। यद् ज्ञानम् अस्माकम् अस्ति, ज्ञानमित्युक्ते प्रत्ययः। यो प्रत्ययः अस्ति आत्मविषयकः प्रत्ययः। आत्मविषयकः ನೀವು ಏನಪ್ಪ ಕತ್ತಲೆಯಲ್ಲೇ ಛಾಯದಲ್ಲೇ ಕೂತಿದ್ದಿ? ಸೊ ಆತ್ಮವಿಷಯಕः यो प्रत्ययः, किं स प्रत्ययः आत्मानुसारी अथवा आत्मानम् अन्यथा प्रस्तौति? आत्मनि यो प्रत्ययः अस्ति, अहमेवं रूपः, अहमेवमस्मि, अहमस्मि इति यो बुद्धि यः प्रत्ययः अस्ति,
किमयं प्रत्ययः आत्मवस्तुवनुसारी अथवा आत्मानम् अन्यथा प्रस्तौति, अन्यथा प्रस्तौति, अन्यथा प्रत्याययति, अन्यथा ज्ञापयति, यथावत् ज्ञापयति अथवा अन्यथा ज्ञापयति तावदेव द्रष्टव्यं। यः प्रत्ययः अस्माकमस्ति आत्मविषयकः प्रत्ययः, आत्मविषयकः प्रत्ययः आत्मानम्, आत्मा तु अद्वितीयः स्वतः सिद्धः, अयं तु प्रत्ययसिद्धं करोति, स्वतः सिद्धं न कृत्वा प्रत्ययसिद्धं करोति, सद्वितीयं प्रस्तौति, सद्वितीयं प्रत्युपस्थापयति, सद्वितीयं आत्मानं परिच्छिन्नम् आत्मतो भिन्नं च यत्किञ्चिदस्ति, आत्मानं परिच्छिन्नतया आत्मतो अन्यत्वेन यत्किञ्चिदस्ति इति एवं सद्वितीयम् आत्मानं प्रत्युपस्थापयति। इदम् अयं प्रत्ययः सद्वितीय प्रत्ययः यो अस्ति, किमयं प्रत्ययः आत्मनः याथात्म्य अनुगुणः, यथार्थतायाः अनुगुणः अथवा तदन्यः अन्यरूपः, अन्यथा इत्युक्ते भ्रान्तिः, विपरीतः, तद् यथार्थो वा अन्यथो वा एवमेव एतदेव परीक्षितव्यम्। अष्टे अनुभवानुसारेणैव परीक्षा भवति। अनुभवाभावे यदि ब्रह्मानुभवः न कस्यचिदस्ति, ते मन्यन्ते ब्रह्मानुभवः न कस्यचिदस्ति, ब्रह्मणः आत्मत्वेन अनुभवो अस्ति, पश्य, ब्रह्मणः जीवत्वेन अनुभवो अस्ति, ब्रह्मणः द्वैततया अनुभवो अस्ति, पश्य, ब्रह्मणः द्वैतरूपेण अथवा जीवरूपेण जीवजगद्रूपेण अनुभवो अस्ति, द्वैतरूपेण अनुभवो अस्ति, किन्तु ब्रह्मरूपेण अनुभवः न कस्यचिदस्ति, अज्ञानिनः नास्ति, सर्वेषां नास्ति, ज्ञानिनः एकस्यैव अद्वितीय अनुभवो अस्ति, अज्ञानिनः नास्ति, अज्ञानी शास्त्रश्रवणं श्रुत्वा गुरुवाक्यं श्रुत्वा अनुभवं नूतनानुभवं प्राप्नोति इति तेषां प्रक्रिया। भेदः अवगम्यते। यदि दट् रेफरेन्स् पायिण्ट् इत्युक्ते कस्य आधारेण अयम् अनुभवः जीवत्वानुभवः द्वैतानुभवः सत्यो वा न वा। सत्य इत्युक्ते को अर्थः? सत्यं मिथ्या इत्युक्ते को अर्थः? सत्यभूतो वा मिथ्याप्रत्ययो वा। वस्तु अनुगुणश्चेत् सत्यभूतः, वस्तुनः अननुगुणश्चेत् मिथ्यारूपः, तावदेव। सत्यं मिथ्या कथं निश्चीयते? प्रत्ययस्य सत्यत्वं वा मिथ्यात्वं वा, प्रत्ययस्य सत्यत्वं वा मिथ्यात्वं वा कथं निश्चीयते? प्रत्ययः यदि वस्तु अनुगुणश्चेत्, यथा वस्तुरस्ति चेत्, यथा वस्तुः अस्ति चेत्, यथा वस्तु यथा अस्ति तथैव प्रत्ययः अस्ति चेत् तत् सम्यक् ज्ञानं। वस्तु एकरूपं प्रत्ययस्तु अन्यथा रूपः, तत्तु मिथ्या प्रत्ययः। अतएव यद् ज्ञानमस्ति अस्माकं, यः प्रत्ययः अस्ति, आत्मानं जगत्वेन जीवत्वेन यज्जानाति, अहं कर्ता भोक्ता जीवः देहेन्द्रियादि मनोरूपः इति यदात्म जन्ममरणादिशीलः इत्यादिकम् आत्मानं जानाति, आत्मानं परिच्छिन्नं च जानाति, आत्मनो भिन्नं जगदस्ति इति। एवम् आत्मानं सदा सद्वितीयं जानाति, आत्मानं परिच्छिन्नं सद्वितीयं च। अयं प्रश्नः अत्र उदेति, किमयं परिच्छिन्नत्वं सद्वितीयत्वं। यथा वस्तु अस्ति, वस्तुनः अन्यथात्वम् अन्यथा रूपेण अस्ति। किमयम् अनुभवः वस्तु अनुगुणः अन्यथा रूपो वा इति कथं निश्चेतुं शक्यते? वस्तुनः आनुगुण्यता विचारणीया। अयम् अनुभवः वस्तुनः अनुगुणो अस्ति न वा? अयं प्रत्ययः जीवबुद्धिः आत्मनः यद्रूपमस्ति वास्तविकं रूपं, तद् वास्तविकरूपस्य अनुगुणो अस्ति
अन्यथा रूपो अस्ति इति कथं निश्चेतुं शक्यते? दट् रेफरेन्स् पायिण्ट् आधाररूपः आत्मा भवेत्। यदि आत्मानमेव न जानाति, आत्मा अनुभवे एव न विद्यते, आत्मा अनुभवे एव नास्ति, कथं निश्चेतुं शक्यते? कथं परीक्षितुं वा शक्यते, परिशीलयितुं वा शक्यते? इदु अस्माकं प्रक्रिया। ते मन्यन्ते परिशीलनाय आत्मानुभवः नास्त्येव, परिशीलनस्य फलरूपेण एव आत्मानुभवो जायते। ते मन्यन्ते ब्रह्मानुभवः परिशीलनस्य फलरूपेण, परिशीलनस्य अन्ते ब्रह्मानुभवो जायते। अन्ते जायते चेत् अधुना विद्यमानप्रत्ययः वास्तविको न वा, सत्यभूतो वा मिथ्याभूतो वा कथं निश्चेतुं शक्यते? आत्माभाव एव। केवलं वाक्यबलेन कर्तुं शक्यते किम्? ते मन्यन्ते वाक्यबलेन अथवा ज्ञानिनां वचनबलेन। ज्ञानिनाम् अनुभवस्तु वचनरूपेण एव आयते। सी ज्ञानिनाम् अनुभवः अस्माकं तस्य वचनेनैव ज्ञायते। ज्ञानिनाम् अनुभवो वा उपनिषदः वचनं वा एकरूपमेव। उभयमपि साधकस्य परोक्षभूतमेव। उभयमपि साधकस्य परोक्षभूतमेव। कथं जानाति? अल्लवे? इदु मुख्य विषय। और ब्रह्मा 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 ब्रह्मैव सत्यम् इति असकृत् शतसहस्रपर्यायं ब्रुवन्ति। ब्रह्मैव सत्यं ब्रह्मैव सत्यं ब्रह्मैव सत्यं, किन्तु सत्यत्वं कथं निश्चीयते? सत्यत्वं कथं निश्चीयते? अनुभवे विद्यमानश्चेत् इन्नೊಂದು आत्मा तु स्वतः सिद्धः अल्लवे? तत् स्वतः सिद्धम् आश्रित्य आधारीकृत्य अनात्मः विचारः कर्तुं शक्यते। आत्मनः स्वतः सिद्धं स्वतः सिद्ध आत्मानम् आधारीकृत्य अन्यस्य यथार्थता अयथार्थो वा निश्चेतुं शक्यते। अयमेव विचारः। विचारो नाम अयमेव एवमेव एतावदेव एतावानेव विचारः। अथ एव अहं प्रत्ययस्य सत्यत्वं मिथ्यात्वम् आत्मनः आधारेणैव कर्तुं शक्यते। आत्माधारेणैव। आत्मा स्वतः सिद्धः। स्वतः सिद्धानुभवः कुत्र अस्ति? जाग्रत् स्वप्न सुषुप्त्योः। जाग्रत् स्वप्न सुषुप्तीनाम् आधारभूतेन स्वतः सिद्धानुभवो अस्ति। जाग्रतः आधारभूतः स्वप्नस्य अस्ति, सुषुप्तिरूपेण स्वयम् अस्ति। सुषुप्तिरूपेण यो आत्मा अस्ति, यो अनुभवः अस्ति, तदेव ब्रह्म, स एव ब्रह्मानुभवः। सर्वेषां प्रत्यक्षः लोकप्रत्यक्षः, सर्वलोकप्रत्यक्षानुभवः। सर्वजन साक्षादनुभवः ब्रह्मानुभवः सुषुप्तिरूपेण अस्ति। सुषुप्तिम् आधारीकृत्य जाग्रत् स्वप्नयोः मिथ्यात्वं निश्चीयते। सुषुप्त्यनुभवम् आधारीकृत्य जाग्रत् स्वप्नानुभवयोः मिथ्यात्वं निश्चेतुं शक्यते। इति इयम् अस्माकं प्रक्रिया। तेषां सुषुप्ति अनुभवोऽपि जीवानुभवः एव मन्यन्ते। सुषुप्त्यनुभवमपि जीवानुभवं मन्यन्ते। अन्ते द्वैतानुभवमेव मन्यन्ते। सुषुप्त्यनुभवोऽपि द्वैतानुभवः, स्वप्नोऽपि द्वैतानुभवः, जाग्रदपि द्वैतानुभवः। एतत्त्रयं विहाय अद्वैतानुभवः न कस्यचिदस्ति। तर्हि कस्य आश्रयेण द्वैतस्य मिथ्यात्वं निश्चेतुं शक्यते? वचनबलात् इति मन्यन्ते। श्रुतिप्रमाणम् इति। श्रुतिप्रमाणम् इत्युक्ते केवलं वचनबलात् विश्वासः कर्तुं शक्यते। वचनबलात् विवेकः कर्तुं शक्यते किम्? वचनबलात् परीक्षा कर्तुं शक्यते किम्? वचनबलात् यथोक्तं विश्वसितुं शक्यते। वाक्येन एवम् उक्तं तत् विश्वसितुं शक्यते। यथा स्वर्गः अस्ति इति ज्ञातुं शक्यते। ज्ञातुमित्युक्ते वचनबलात्
वचनं ब्रूते स्वर्गः शरीरस्य पतनानन्तरं शरीरत्यागानन्तरं स्वर्गं गच्छन्ति पुण्यात्मानः इति शास्त्रवचनं निराकर्तुं न शक्यते। अत एव सत्यं भवेदिति। किन्तु तत् स्वर्गस्य शास्त्रोक्तस्य स्वर्गस्य सत्यत्वं न वा इति परीक्ष निश्चेतुं शक्यते किम्? परीक्षितुं शक्यते इति किम्? कैन् यू वेरिफै किम्? परीक्षा इत्युक्ते परिशीलनं। परिशीलनमिति वेरिफिकेशन्। स्वर्गस्य अस्तित्वं परिशील्य निश्चेतुं शक्यते किम्? परिशील्य निश्चयः कस्य भवति कस्य न भवति? ಇದು ನಾನು ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಮತ್ತೆ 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 ಸಚ್ಚಿದಾನಂದ ಸ್ವಾಮಿನಾಂ ಪ್ರಕ್ರಿಯಾಯಾः ವಿಶೇಷಃ ಕಃ ಅಯಮೇವ ವಿಶೇಷಃ. ಸಿ ಅನುಭವೇ ವಿದ್ಯಮಾನಸ್ಯೈವ ಪರೀಕ್ಷಾ ಕರ್ತುಂ ಶಕ್ಯತೆ. ನಿತ್ಯಪರೋಕ್ಷಸ್ಯ ಅನುಭವೇ ಅವಿದ್ಯಮಾನಸ್ಯ ಪರೀಕ್ಷಾ ಕರ್ತುಂ ನ ಶಕ್ಯತೆ. ವಿವೇಕಃ ಕರ್ತುಂ ನ ಶಕ್ಯತೆ. ಯಥೋಕ್ತಂ ಅಂದರೆ ವಚನೇನ ಯಥೋಕ್ತಂ ಶ್ರುತಿವಚನೇನ ಯಥಾ ಉಕ್ತಂ ತಥೈವ ಅಂಗೀಕರ್ತುಂ ಶಕ್ಯತೆ, ವಿಶ್ವಸಿತುಂ ಶಕ್ಯತೆ. किन्तु परीक्षा कर्तुं न शक्यते, वेरिफिकेशन् कर्तुं न शक्यते. वेदान्तो नाम विचारः, विचारो नाम वेरिफिकेशन् एव, परीक्षा एव. वेदान्तः कः? विचारशास्त्रं. विचारो नाम कः? परीक्षा. परीक्षा मीन्स् वेरिफिकेशन्. विचार ಅಂದರೆ वेरिफिकेशन् अष्टे. एग्जामिनेशन् इति नाम किं? वेरिफिकेशन्. कर्तुं शक्यते? कस्य शक्यते? एनिथिंग यू टेक इट इन लाइफ सामान्यतया गृहाण कस्य परिशीलनं कस्य वेरिफिकेशन शक्यते कस्य न शक्यते. अनुभवात् बाह्यं परीक्षितुं न शक्यते. अनुभवे विद्यमानं किंचित् सी अनुभवे अस्ति किंचित्, किन्तु तद् विषयकः किंचित् भ्रान्तिः सन्देहः अस्ति. अनुभवे अस्ति अनुभवरूपः किन्तु संदिग्धानुभवः अथवा अन्यथा अनुभवः अल्लवे. कन्फ्यूस्ड अनुभवः, संदिग्ध अनुभवः, अन्यथा अनुभवः, किन्तु अनुभवः. पश्य, संदिग्ध अनुभवः किमुच्यते? संदिग्ध अनुभवः अन्यथा गृहीतः, एतद्वा तद्वा इति अनिश्चित अनुभवः. अनिश्चितोपि अनुभवः एव. सी अनिश्चितः कदा शक्यते? अनुभव एव संदिग्धत्वात् अनिश्चितः शक्यते. संदिग्धत्वात् अनिश्चितः, अन्यथा गृहीतत्वात् अनिश्चितः. तादृश अनिश्चित अनुभवः अनुभवसाहाय्येनैव निश्चेतुं शक्यते. अनुभवः ಅಂದರೆ ಸ್ವತಃ ಸಿದ್ಧः. स्वतः सिद्ध आत्मविषयकः प्रत्ययो अस्ति. स्वतः सिद्ध अनुभव विषयकः बुद्धिरस्ति. बुद्धिरित्युक्ते प्रत्ययः. किमयं प्रत्ययः? स्वतः सिद्ध अनुभवस्य अनुगुणः स्वतः सिद्ध अनुभवात् भिन्नः. अयमेव परिशील्य निश्चेतव्यः. अयं वेदान्तः, अयं शंकर वेदान्तः, अयं सच्चिदानंद वेदान्तः, अयं सांप्रदायिक वेदान्तः, गौडपाद वेदान्तः, सुरेश्वर वेदान्तः. अन्ये तु एवं न ब्रुवन्ति. अयं भेदः. आदरिंद यारे वेदांत हेळलि, यदि यक्कश्चन वेदान्तं ब्रुवति स वेदान्तः कथमस्ति इति परिशीलनाय एतत् मनसि निधाय परिशीलयितव्यम्. कस्यचित् नूतन वेदान्तिनः अथवा कस्यचित् अपरिचित वेदान्तिनः वेदान्त प्रवचनं शृणोति. तस्य वेदान्तः सांप्रदायिको वा अनुभवानुसारी वा संप्रदाय शुद्धो वा अनुभवानुसारी न वा इति एवं परिशीलनीयं. परिशील्य निश्चेतव्यं. केवलं तर्कबलात् वचनबलात् सर्वं निरूपयति निरूपणमिति शक्यते. निरूपणं परिशीलनम् ಅಂದರೆ वेरिफिकेशन्. निरूपणम् अथवा परिशीलनम् एतत्तु वेरिफिकेशन् इति अर्थे प्रयुज्यते. निरूपिते सति ಅಂದರೆ आन् वेरिफिकेशन्, परिशीलिते सति आन् वेरिफिकेशन्. परीक्षा, परिशीलनं, निरूपणं, दीस् त्री मीन् वेरिफिकेशन्. परिशीलनम्, अन्वेषणं,
सर्वथा अज्ञातस्य अन्वेषणं न भवति भवति किं सर्वथा अज्ञातः सर्वथा अज्ञातस्य अन्वेषणं कथं करोति दृष्ट्वापि अयमेव इति कथं निश्चिनोति how does he recognize even if he sees how does he recognize अल्लवे न शक्यते निश्चेतुम् अतएव स्वतः सिद्धः इत्युक्ते सर्वलोक अनुभव सिद्धः आत्मा स्वतः सिद्धः सर्वलोक अनुभव सिद्धः इदमेव तस्य लक्षणं परमात्मनः सत्यस्य लक्षणं किं स्वतः सिद्धता एव तस्य लक्षणं स्वतः सिद्धः न केनचित् प्रमाणेन सिद्ध्यति स्वतः सिद्धता इदमेव तस्य लक्षणम् अद्वितीयत्वं तस्य लक्षणम् सद्वितीयं चेत् पराधीनो भवति परेण सम्बद्धो भवति न केनचित् सम्बन्धश्चेत् न केनचित् सम्बद्धः स्वतन्त्रो भवति अद्वितीयः एव स्वतन्त्रो भवितुमर्हति अतएव स्वतः सिद्धः अद्वितीयः स्वतन्त्रः इदं तत्त्वम् ई तत्त्वं कुत्र अस्ति स्वानुभवे अस्ति सर्वेषाम् अनुभवः एव लोकप्रसिद्धः सर्वलोकप्रसिद्धानुभवः इदम् अनुभवम् आश्रित्य वेदान्तविचारः कर्तुं शक्यते अतएव अनुभवसिद्धः अथवा प्रसिद्धः फर्स्ट वी हैव टू से तत्वम इज प्रसिद्धम तत्वम प्रसिद्धम प्रसिद्ध विषयकः भ्रान्तिर्भवति सि अविद्या इत्युक्ते एतत् तदेव पुनः पुनः वदामि तदेव उक्तमेव तत्र प्रतिबन्धकः अविद्या प्रतिबन्धः अविद्या इत्युक्ते कीदृशः कथमस्ति तस्य किञ्चित् अन्यथा ग्रहणमेव अविद्या अंद्रे अनुभवे विद्यमानस्य किञ्चित् अन्यथा ग्रहणमस्ति किञ्चित् सन्देहो अस्ति अल्लवे सन्देहः अस्ति अन्यथा ग्रहणमस्ति अतएव विचारयितव्यः परिशीलितव्यः वेरिफिकेशन् कर्तव्यः अष्टे अतएव वेरिफिकेशन् एव वेदान्तः न तु अज्ञातस्य ज्ञापनं सर्वथा अज्ञातस्य ज्ञापनं वेदान्तो न भवति वेदान्त प्रमाणं सर्वथा अज्ञात ज्ञापक ज्ञापनं न भवति किन्तु ज्ञातस्यैव संदिग्धस्य निरूपणं संदिग्धस्य परिशीलनम् अन्यथा गृहीतस्य परिशीलनं तेन अन्यथा ग्रहणं बाधित्वा यथार्थं जानाति तावदेव इदु वेदांत विचार ಈಗ ಇದು ಮನಸ್ಸಿನಲ್ಲಿ ಇಟ್ಕೊಂಡು ಏತತ್ ಸರ್ವಂ ಯದದ್ಯ ಉಕ್ತಂ ಏತತ್ ಸರ್ವಂ ಮನಸಿ ನಿಧಾಯ ಕಸ್ಯಚಿತ್ ಪ್ರವಚನಸ್ಯ ಪರೀಕ್ಷಾ ಅಥವಾ ಪರಿಶೀಲನಂ ಕಾರ್ಯಂ ತಸ್ಯ ಪ್ರವಚನಂ ಏವಮಸ್ತಿ ನವ ಇಚ್ಛಾ ಅನಿತ್ಯ ಆತ್ಮ ನಿತ್ಯಃ इति शास्त्रे उक्तमस्ति कामः अनित्यः कामः अनित्य इत्युक्ते लौकिकदृष्ट्या विचारं कुर्वन्ति कामस्य अनित्यत्वं शास्त्रोपदिष्टं वा लौकिकानुभवसिद्धं वा कामानाम् अनित्यत्वं लौकिको न जानाति किं पश्य लौकिकं पश्य कस्मैचिदपि परमलौकिकम् अत्यन्तसामान्यजनं पृच्छ अयिभो कामः नित्यो वा अनित्यो वा पृच्छ इच्छा नित्यो वा अनित्यो वा इच्छा अनित्य इति स्वयं जानाति ओके अहम सामान्य मनुष्यः इच्छां करोमि इत्युक्ते डिज़ायर एंटरटेन द डिज़ायर इच्छां करोमि इच्छां करोति चेत् इच्छाः जायन्ते कामाः जायन्ते किन्तु जायन्ते स कामः कदाचित् अपाक्रियते अपाकरणं नाम कामः पूर्यते कदाचित् न पूर्णमपि त्यक्तुं शक्यते अथवा स कामः कामान्तरत्वेन परिवर्तते अतएव लौकिक इच्छाः आयान्ति गच्छन्ति इच्छा अनित्या कस्य इच्छा मयि अस्ति इच्छा विषय विषयकः मयि अस्ति इच्छा मयि अस्ति इच्छा विषय विषयकः
विषयविषयिका इच्छा अस्ति। इच्छाः परिवर्तयन्ति, आत्मा न परिवर्तते। अत एव आत्मा नित्यः इत्युक्ते इति एवम् उपदिष्टे किं भवति? जीवस्य लौकिक इच्छाः भवन्ति, इच्छाः परिवर्तयन्ति, जीवस्तु नित्यः इति जीवनित्यत्वं निश्चिनोति। अत्र अनेन एतादृशविचारेण एतादृशवेदान्तबोधनेन जीवात्मनः निश्चयो भवति, लौकिक इच्छानां परिवर्तनशीलता ज्ञायते। लौकिक इच्छानां परिवर्तनशीलता ज्ञायते। लौकिक इच्छानां परिवर्तनशीलत्वं, जीवात्मनः नित्यत्वं शास्त्रेण उपदेष्टव्यं किं? स्वयं न जानाति, न जानाति। लोकसिद्धमेव, लोकानुभवसिद्धमेव, लौकिकाः जानन्ति एव। शास्त्रेण उक्तं चेत् तत् अनुवादमात्रम्। अयं शास्त्रोपदेशो न भवति, एवं किल? नायं शास्त्रोपदेशः। तर्हि शास्त्रोपदेशः कः? कामः अथवा इच्छा यदुच्यते, कामः एव जीवः। जीवः कदाचिदपि कामनारहितो न भवति। जीवः कदाचिदपि कामनारहितो न भवति। कुतः? अविद्याकामकर्माणि। अविद्याकामकर्माणि जीवे सन्ति इति नार्थः। जीवलक्षणमेव अविद्याकामकर्माणि। एवं अयं शास्त्रोपदेशः। अयं शास्त्रेणैव ज्ञातुं शक्यते, न तु लौकिकविचारेण। शास्त्र किं ब्रूते? अविद्याकामकर्माणि जीवस्वभावः एव, जीवलक्षणमेव। दिस् इस् द वेरी क्यारेक्टर् ऑफ जीव। अविद्याकामकर्माणि, अविद्या इत्युक्ते अध्यासः। अध्यास इत्युक्ते अन्यथा ग्रहणम्। आत्मानं ब्रह्मत्वेन अभिज्ञाय, आत्मानं स्वतः सिद्धम् अद्वितीयं ब्रह्म अभिज्ञाय, आत्मानं परिच्छिन्नं जीवं सद्वितीयं जानाति। अयं जीवभावः। जीवभावः एव अध्यासरूप एव जीवत्वं। यदा अध्यासरूपो अस्ति, जीवत्वम् अस्ति, कर्तृत्वं भोक्तृत्वम् अस्ति, कर्तृत्व भोक्तृत्व ज्ञातृत्वम् अस्ति, तदा इच्छा भवत्येव। इच्छापि स्वाभाविकेन भवति। यावत् जीवभावः तावत् इच्छा अस्ति। यावत् जीवभावः कदा अस्ति? यावत् जाग्रदवस्था अस्ति, यावत् स्वप्नावस्था अस्ति, तावत् जीवभावः अस्ति। जीवभावो अनादि। जीवभावत्वम् अनादि। जीवभावत्वम् अनादि इत्युक्ते इच्छापि अनादि। इच्छापि अनादि। ಇವರೇನು ಹೇಳ್ತಾರೆ? ಇಚ್ಛಾ ಅನಿತ್ಯ ಹೇಳ್ತಾರೆ. ಅಯ್ಯೋ ರಾಮ, ಇಚ್ಛಾ ಅನಿತ್ಯ ಅಂದರೆ ಲೌಕಿಕ ಇಚ್ಛಾ ಅಂದ್ಕೊಳ್ತಾ ಇದ್ದಾರೆ. ಅಲ್ಲಪ್ಪ, ಇಚ್ಛಾ ಅನಾದಿ ಅನಂತಹ. ಇಚ್ಛಾ ಅನಾದಿ ಅನಂತಹ. ಏಕೆ? ಜೀವಭಾವೋ ಯಥಾ ಅನಾದಿ ಅನಂತಹ, ಇಚ್ಛಾಪಿ ಅನಾದಿ ಅನಂತಹ. ಕುತಃ? ಇಚ್ಛಾ ಜೀವಸ್ಯ ಲಕ್ಷಣಂ. ಅವಿದ್ಯಾ ಇತ್ಯುಕ್ತೆ ಅನ್ಯಥಾಗ್ರಹಣಂ. ಅವಿದ್ಯಾ ಅಥವಾ ಅನ್ಯಥಾಗ್ರಹಣಂ ಜೀವಸ್ಯ ಲಕ್ಷಣಮೇವ. ಇಚ್ಛಾಪಿ ಜೀವಸ್ಯ ಲಕ್ಷಣಮೇವ. कर्मापि जीवस्य लक्षणमेव. कर्म इत्युक्ते कर्तृत्वं. कर्तृत्वं जीवस्य लक्षणं वा, कर्तृत्वं जीवस्य तात्कालिक अनुभवो वा? पश्य, कर्तृत्वं जीवस्य लक्षणं वा, तात्कालिक अनुभवो वा? जीवस्य लक्षणमेव। तथैव इच्छापि जीवस्य लक्षणम्, अविद्यापि जीवस्य लक्षणम्। अत एव अविद्याकामकर्माणि जीवस्य लक्षणमेव। ಈಗ ಹೇಳು, ಇಚ್ಛಾ ಅನಿತ್ಯ ಅಂದರೆ ಅರ್ಥವೇನು? ಇಚ್ಛಾ ಅನಿತ್ಯ ಅಂದರೆ ಜೀವತ್ವಮೇವ ಅನಿತ್ಯಂ. ಅನಿತ್ಯಂ ಇತ್ಯುಕ್ತೆ ಅಧ್ಯಸ್ಥಂ. ಕದಾ? ಜಾಗ್ರದವಸ್ಥಾಯಾಂ ಜೀವತ್ವಮಸ್ತಿ, ಸ್ವಪ್ನೆ ಜೀವತ್ವಮಸ್ತಿ, ಸುಷುಪ್ತೌ ಜೀವತ್ವಂ ನಾಸ್ತಿ. ಅನಿತ್ಯಂ ಅಂದರೆ ಹೀಗೆ ವಿಚಾರ ಮಾಡಬೇಕು. ಜೀವಸ್ಯ ಅನಿತ್ಯತ್ವಂ ಅಂದರೆ ಅವಸ್ಥಾಯ ಅನಿತ್ಯತ್ವಂ. ಅವಸ್ಥಾರಹಿತತ್ವಂ ಸುಷುಪ್ತಿ. ಸುಷುಪ್ತಿರ್ನಾಮ ಬ್ರಹ್ಮ, ತದ್ ಅವಸ್ಥಾರಹಿತಃ. ಅವಸ್ಥಾ ಆತ್ಮನಿ ಅಧ್ಯಸ್ಥರೂಪೇಣ ಭಾತಿ ಅಲ್ಲವೇ? ತಥಾ ಜೀವತ್ವಂ ಆತ್ಮನಿ ಅಧ್ಯಸ್ಥಂ, ಕಾಮಃ ಅಧ್ಯಸ್ಥಃ. ಅವಿದ್ಯಾಕಾಮಕರ್ಮಾಣಿ ಆತ್ಮನಿ ಅಧ್ಯಸ್ಥಾನಿ. ಆತ್ಮನಿ ಭಾಂತಿ, ಕಿಂತು ಆತ್ಮ ಸ್ವಯಂ ಅವಿದ್ಯಾಕಾಮಕರ್ಮರಹಿತಃ, ಜೀವಭಾವರಹಿತಃ. ಸುಷುಪ್ತಿ ವಿಚಾರೇಣ, ಸುಷುಪ್ತಿ ಪರೀಕ್ಷಣಯ ಕಿಂ ಭವತಿ? ಅಹಂ ಅವಿದ್ಯಾಕಾಮಕರ್ಮರಹಿತೋಹಂ ಇತಿ ಜ್ಞಾಯತೆ. ಈ ತರಹ
अविद्या अनित्य अनित्य इत्युक्ते अध्यस्थ अनित्य इति कालगतत्वम् इति नार्थः अनित्यत्वम् इत्युक्ते कालगतत्वम् इति नार्थः काले काले इच्छा जायते काले इच्छा अपगच्छति इति नार्थः इच्छा अनादि अनन्तः जीवेन सह वर्तते जीवस्वभावः एव इच्छा यदा जीवः अनादि अनन्तः इच्छापि अनादि अनन्तः इच्छा विषयः परिवर्तते इच्छा तु अस्त्येव येन केनापि रूपेण इच्छा भवत्येव अतएव अत्र अनित्यम् इत्युक्ते जीवस्य अध्यस्तत्वं मिथ्यात्वमेव अनित्यं जीवत्वम् अथवा सकामत्वं कामसहितत्वं जीवत्वमेव यथा जीवत्वम् अनित्यम् अनित्यम् इत्युक्ते ब्रह्मणि अध्यस्तत्वं तथा सकामत्वम् आत्मनि अध्यस्तम् एवं इच्छा अनित्या अंद्रे अध्यस्थ आत्मा स्वयं इच्छारहित नित्यम् इच्छारहित आत्मनः चैतन्य रूपत्वात् इच्छारहित इत्युक्ते को अर्थः इच्छारहित कामनारहित इत्युक्ते को अर्थः यदा कामः न भवति तदा किं भवति पूर्णत्वं भवति कामराहित्यं किं सूचयति पूर्णत्वं सूचयति काम अस्ति इत्युक्ते को अर्थः द्वैतमस्ति कामः किं सूचयति द्वैतं सूचयति असंपूर्णतां सूचयति अल्लवे कामः किं सूचयति आत्मनि असंपूर्णतां सूचयति द्वैतं सूचयति कामराहित्यम् इत्युक्ते डिसैरर् डिसैर्ड् डिसैर्ड् इति द्वैतराहित्यं निष्कामत्वम् इत्युक्ते कामनाराहित्यम् इत्युक्ते यावत् जीवभावो भवति यावत् डिसैरर् कामी भवति तावत् कामः भवत्येव यदा कामः कदा भवति यदा कामी न भवति कामी इत्युक्ते जीवः कर्ता भोक्ता कर्तृत्व भोक्तृत्वमेव अध्यस्तत्वं निश्चीयते तदा आत्मा द्वैतरहितो भवति अध्यासरहितो भवति अविद्यारहितो भवति तत् स्वतः सिद्ध ब्रह्मैव निष्कामः परिपूर्णः एवं कामः नित्यः इति निश्चेतुं शक्यते ಇದು ಸ್ವಾಮೀಜಿ ಪ್ರಕ್ರಿಯೆ ನೀವು ಕೇಳು ಸ್ಟಾಪ್ ಮಾಡಲಾ ಅರ್ಧ ಗಂಟೆನೇ ಹೇಳಿದೆವಪ್ಪ ಸಾಕು ಯಾ ಮಾಡಬೇಕಾ